సాయంత్రం ప్రదోషకాల సమయానికి పొద్దున పూట వేద పారాయణం ఋగ్వేదంలో పవమాన పారాయణం యజుర్వేదంలో అశ్వమేద పారాయణం అథర్వవేద పారాయణ జరిగిన తర్వాత సాయంకాల పూట ప్రదోషకాల సమయానికి సభ చేసుకుంటూ ఉన్నాము ఈరోజు భాద్రపద బహుళ ఏకాదశి ఈరోజు మనం వేద స్వస్తిని ప్రారంభించుకోబోతున్నాము ओम श्री द्रुप्यनम हरे ओ अपवित्र पवित्रो गा सर्वावस्था अंगतो विवा यस्मरेत पुंडरीकाक्षं सभास्य भ्यन्तर शुजिहि पुंडरीकाक्षं पुंडरीकाक्षं पुंडरीकाक्षाय नमः आजम्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा गोविन्दाय नमः विष्णुवे नमः सोधना මहा त्रृवित्रमा මहा वाමनाय नමहा श्री धरा नමहा कृषी केशाए මहा पत्मना भा नමहा बामोधरा न महा शंකर्षणय नමहा वासुद य नමहा प्र्यमदाय नමहा अनिरुद्धाय नමहा पරष नमाय नමहा अधौ सदाय नමहा काररसभा नමहा अच्चुदाय මहा ජनातना न महा पत्ररा नමहा खर न महा

प्रवर्तम सेहकल वैवस्वन्वतरे कलियुगे प्रथम पदे जंबूद्वीपे भारतवर्षे भरतखंडे मेरोड दक्षिण दिग्भागे श्रीशैलमहावे मध्य प्रदेश समस्तदेवता गोब्राह्मण हरिहर गुरी जन्म सधौ अस्म वर्तमान व्यावहारी चांद्रमा स्वस्तिश्री क्रोधनाम संवत्सरे दक्षिणानेशरतौ भाद्रपदमासे

వస్త్రరత్నకాంచన దివ్యాభరణాది విరవచ్చిన సకల భోగానుభవ శక్త్యర్థం శ్రీదేవి వేద విద్యాలయే ఉత్తరోత్తర అభివృద్ధి శక్త్యర్థం సర్వేషాం ఛాత్రాం సర్వేషు పరీక్షాసు ఉత్తీర్ణత శక్త్యర్థం విద్యాభివృద్ధి శక్త్యర్థం పక్షే పక్షే ప్రయుక్త శ్రీ పక్షే పక్షే ప్రయుక్త వేద పారాయణానంతరం వేద స్వస్తి अरिष्ये तेना प्रथमतः रुग्वेद पॉमाना अंतर गदा वेदस्वस्थी ओम् गनाना आद्वा गनपादिम्हवामहे गमिंका वीनापू पमश्रावस्तमं येष्टराजं प्रम्वाना निशिजे इन्द्रगणाभये गणेश्पमा हरविप्रदमं कविनाम नरदेत तत्क्रिय देविं चनारे महामत्कमं गवं चित्रमर्च्चा नन्दनो सरस्वती वाजे ए भरवाजिनी वदीं विघ्नाका श्री महागण आदिभदयै नमः श्री नमः श्रीदुर्भ्यो नमः हरिः ॐ साक्षान्मूलप्रमाणाय विष्णो रमित तेजसे आद्याय सर्ववेदाना ऋग्वेदाय नमो नमः ॐ ए सोमास दे आश वो रथा इव प्रवाचिनः स्वर्गा सृष्टा आहेशता एते वाता इवोरवः रवः पर्जन्यस्येव वृष्टयाः अग्नेरेव भ्रमावृथा एते पूता विपश्चिदसो मा सो दध्या शिरः एते मृष्टा मृत्याः स्रवांसोणश्रमुः यक्षन्तः पथोरजाः एते मृष्टा निरोदासोऽपि उतेदमुत्तमम् रजाः तन् त्वन्वानमुत्तमप्रवताशता उदेभ्याम जगव्यानि धारयः तदन्तोदः सोमा सृग्रमाशवोमधोर्मदस्य धाराया अधिविश्वानि काव्या अनभ्रत्ना आयवः पदन्नवीयो अक्रमः रुचेजानन्तसूर्यम्

<laughs> अस्य पी त्वामदा नामिन्द्रो वृत्राण्यप्रति जघाना जघणच्च प्रतोमासन्विशःपवामाना इन्द्रावः श्रीणाप्समृन्दरा अधिगावो धन्विशरा पुनः प्रवदाय दीः पुना इन्द्रामाचता प्रपावमाण धन्वति सोमेन्द्राय माता वे द्रुभिर्यतो

वायवे मदाः पवानधिया हितो धर्माणा वायुमाविश सन्देशरे वृषा कवितामह विश्वारूपाण्या विषन्पूर्णानुयाति हर्यतः यत्रामृता सा ते हरिष जनयङ्गिरः इंद्रंक चन्क विक्रादु आपावस्वमदिंतम पवित्रंदारायागवे आर्कास्ययोणी वासतं तमा मृप्षंत वाजिना मुपस्थे अधी तेरधी निप्राजो अन्व्या अधिया तंकावो अभ्यानुषत नहस्नादारनक्षितं इंद्रंध्र्तारमाजि�

व्योवारं विधावे एष पवित्रे अक्षरं सोमो देवेभ्यः सुतः विष्मादामान्या विशन् एष देवस्व धियो नावत्यः पुत्रहा अभिद्रोणानि धावति एष सूर्यामरोच गनिकृत दशभिर्यतः अभिद्रोणानि धावति एष सूर्यामरोद यत्पवामानाः विश्व विश्वपुनानर्षति

भवावाजानाम् पतीः तुभ्यम् माताभिप्रियः सुभ्यामर्षन्ति सिन्धावः स्वमवर्धन्ति ते महाः आप्याय स्वसमेजते विश्वतः स्वमविष्ण्यम् भवावाजस्य सङ्गते सुभ्यम् गावो कदम्बयो बभ्रोक्षीतम् परिशिष्ठे अधिसानावि स्वायुधस्याते सुतो भुवानस्य पदे वयम्

अस्मिन्देहित्यमज्जा मगवत्यस्त्रवकिंचा सन्नमेधा मदस्त्रवा हा उम् प्रसोमा आजहा सोमा आसो मदचुदा हा मदचुदा श्रवासे मदचुदा इदि नो मगवना हा मगवना इदि मगवना हा सुदा विदते विदते अक्रमो अक्रमो रित्य अक्रमो आदि इम इम त्रदश्या रतश्ोशानोशानो हरी हरीं हिन्वती हिन्व्यत्री अद्रिभ्यत्री इंदुद्र आय इंद्र आय इति पीतय पीतए आदि इम इं हमस हमसो यथा आ यथा आ गणम गण विश्व विश्वशत अविवशन्मति मति मतिम नगोभि गोभी गोभिरज्यते अज्ञा इत्यज्ञा हैं उभयसो ओमाहु उभय इत्युभय सोमावचाकाश तो अवचाकाशन वर्गा हा अवचाकाश दित्या वा चाकाश तो मुर्गों ना न दक्ता हा तक तो अरिष्यसी अरिष्यसी तेरिष्यसी सेतन रतस्या रतस्ययोनि योनि मा यत्या अभिगलवा हा गावो ओ अनुषदा नोषत योषा आ योषा आ जा योषा आ जारमे प्रियम जारमे वेति जारम इवा प्रियम इति प्रियम अगन नाजिम आजिम यथा यथा आ हितम हितम इति हितम अस्मे धे एहि अस्मे इत्यस्मे धे जमतो जमत जशा हा जमत इति जमतो जशो ओ मगवत भ्या हा

मगवद्भ्यो मगवद्भ्य मगवद्भ्य मगवाद्य मह्यम मह्यं च मह्यम मह्यं च मह्यम मह्यं चेती चनि मेधा मेधा सनि सनि मेधा मेधा मुतोत मेधा मेधा मुता उत श्रवा श्रव इति श्रवा अस्मे धे एहि धे ह्यस्मे अस्मे धे एहि ध्युमध्युमध्ये एह्यस्मे अस्मे धे एहि अस्मेस्में जुमजिम्धे ए जुमदशो ओ जुम्मध् ए जुम्ध्यषा जुम्ध्यशोयशो अमज्जिमशो ओ मगवद्यो मगवद्यो यशो ओ जुमज्जिमशो ओ मगवद्द्य जुमति यशो ओ मगवद्यो मगवदशोयशो ओ मगवद्य चगवद्यो यशोयशो ओ मगवद्य मगवद्य च मगवद मगवद्य मह्यं चगवद मगवद्यम मगवद्य मघववाद्यम मह्यंंचमह चमह चमह मह्यंंचम महिंचेती चल मेध मेध सन जन मेध मुत मेध सनीं सनीं मेधा मुता मेधा मुतोत मेध मेधा मुतश्रमश्रवा उत मेध मेधा मुतश्रवा

वामे भूतिदो मङ्गलप्रदः यदुर्वेदपुरुषाय नमः श्रीगुरुभ्यो नमः हरिः ॐ युञ्जन्ति प्रथमित्याह असौ वा आदित्यो प्रथः आदित्यमेवास्मै युनक्ति अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति चरन्तमित्याह वाजुर्वै चरन् वाजुमेवास्मै युनक्ति परितस्थुज इत्याह इमे वै लोकाः परितस्थुजः इमानेवास्मै लोकान्यक्ति रोचन्ते रोचनादिवि इत्याह नक्षत्राणि वै रोचनादिवि नक्षत्राण्येवास्मै रोचयति युञ्जन्त्यस्य काम्येत्याह कामानेवास्मैनक्ति हरिव भक्षसेत्याह इमे वै हरि विवक्षस इमे एवास्मै युनक्ति शोनाधिष्ठो नृवाहसेत्याह अहोरात्रे वै नृवाहसा अहोरात्रे युनक्ति एता एवास्मै देवतायुनक्ति स्वर्गस्य लोकस्य धमष्ट्यै केतुं के गृण्वन्न केतव इति ध्वजं मुञ्चति दिश एवै न कुंराज्ञाङ्गमयति

वायुमेवास्य परस्तात्तथात्यावृत्त्यै यथा वै हविजो गृहे तस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति यदस्योपाकृतस्य लोमा निषीयन्ते यद्बालेषु काचनापयन्ति लोमान्येवास्य तत्सम्भरन्ति भोर्भवस्वरित प्राजापत्याभिरावयन्ति प्राजापत्यो वा अश्वः

अपबा बा ए तस्मातेन इन्द्रियं पसवश्रेः कामन्दि योऽश्वमेधय नगतते पसवस्वाञ्जन्दुकागत्रेण चंदते तमहष्यभ्यनक्ति तेजोबा अच्यं तेजो गगत्रि तेजसैवास्मै तेजो वरन्धे रुत्रास्मान् जन्दत्रैष्टभेन तो चंदसे दिबावात ते तेजोबा तेजस्वी वास्तविं ऋग्यम वर्ण्ड है आदित्यस्वां अन्जन्तु जागते न चंद्रसेत बरेव्रिक्ति तेजोवा अच्युम्भ भष्वोद्गति तेजस्वी वास्तविं भषोन वर्ण्ड है पत्नजोप्यं जन्ति श्रृग्वावा एतद्द्रोपम कत्पत्ने जहा श्रृग्वमेवास्पिन्तद्धाति नात्मा तेज़

ಗಣನಾಥ ಸರಸ್ವತಿ ಬೃಹಸ್ಪತಿ ಪಂಚೆ ಪ್ರತಿ ಪೂರ್ಣಸಂಕುಲಕ್ತಿ ಮಹಾಪೇನಿಷ್ಟು ಅಥರ್ ವೇದ ಪುರುಷ್ಯೋ ಹರಿ ಓ

रुद्रशामित्रान् विध्यतु यः सपत्नो यो सपत्नो यश्च द्विषन्छपात् नः देवां सर्वे ज्योर्वन्तु ब्रह्म वरमन्तारम् अदावसो मास्मिन् यज्ञे मारुतो मृता नः मानो अनो अभ्यसेन

गिरिनाथ साक्षात्कार परमाधिष्ठानसत्यव्रत नामाङ्कित काञ्चीदिव्यक्षेत्रे शारदामण सुस्थितानाम् निरन्तरालङ्कृता शान्तितान्तिपक श्रीचक्रप्रतिष्ठा विख्यादेशोऽलङ्कृतानां निखिलपाषण्ड शण्ड कनद्गोद्घाटन विशदीकृत वेदवेदान्तमार्गसन्मद प्रतिष्ठापकाचार्याणाम् श्रीमत्परमहन्त Yeah.